नमो नमः। अहं गल्मडुवे सुमेधः अस्मि। अद्यत्वे श्रीलङ्कायां संस्कृतसम्भाषणपाठमाला चलति। परन्तु बहवः जनाः संस्कृतमाध्यमेनैव किञ्चित् वक्तुम् अथवा सम्भाषणं कर्तुं न इच्छन्ति। अहमपि पूर्वे तथैव। परन्तु अपरसमये अहं चिन्तितवान् संस्कृतमाध्यमेन सम्भाषणं कर्तव्यं कथं कर्तव्यम् इति। तदा अहम् एकः आचार्यः मिलितवान्। सः अद्यावधि रम्बुक्कनप्रदेशे माजनगामी अस्ति। सः जालपुटमाध्यमेन संस्कृतसम्भाषणकक्षा चलति। तर्हि अहमपि तस्य कक्षां प्रति गतवान्। तदा अहं ज्ञातवान् सम्भाषणं दुष्करं न इति। स तथा एव सरलम् इति। स अतीव स्नेहेन अतीव सरलतया लीलतया गौरवेण संस्कृत सम्भाषणशिबिरं चालयति। तर्हि अहमपि अद्यत्वे संस्कृतमाध्यमेनैव किञ्चित् वदामि। भवन्तः अपि इदानीं पश्यन्ति अहं संस्कृतमाध्यमेन सम्भाषणं करोमि। अहं चिन्तयामि यत् यः कः संस्कृतमाध्यमेनैव संस्कृतेन सम्भाषणं कर्तुम् इच्छा अस्ति, ते अपि अस्माकं कक्षायाम् आगन्तव्यम् इति। तर्हि अहम् आयाचनं करोमि, आराधनां करोमि। अस्माकं कक्षायां कृते आगच्छन्तु, पठन्तु। निश्चयेन भवन्तः सर्वे अपि अग्रिमे दिने संस्कृतभाषिताराः भवन्ति। धन्यवादः।